श्री प्रत्यंगिरा सर्वार्थ साधक कवचम् देव्योवाच भगवन् सर्वधर्मज्ञ सर्वशास्त्रार्थ पारग देव्याः प्रत्यंगिरायाश्च कवचं यत् प्रकाशितम् सर्वार्थ साधनं नाम कथयस्व मये प्रभो भैरव उवाच शृणु देवी प्रवक्ष्यामि कवचं परमाद्भुतं सर्वार्थ साधनं नाम त्रैलोक्ये चाति दुर्लभं सर्वसिद्धिमयं देवे सर्वैश्वर्यप्रदायकं पठनात् श्रवणान् मर्त्यास्त्रैलोक्यैश्वर्यभाग् भवेत् सर्वार्थ साधकस्यास्य कवचस्य ऋषिः शिवः छन्दो विराट् पराशक्तिर्जगद्धात्री च देवता धर्मार्थ काम मोक्षेषु विनियोगः प्रकीर्तितः विनियोगः श्री सर्वार्थ साधक कवचस्य शिव ऋषेः विराट् छन्दः श्रीमत्प्रत्यंगिरा देवता ऐं बीजं ह्रीं शक्तिः श्रीं कीलकं श्री सदाशिवदेवता प्रीत्यर्थे पाठे विनियोगः ॐ प्रणवं मे शिरः पातु वाग्भवं च ललाटकं ह्रीं पातु दक्षनेत्रं मे लक्ष्मीर्वामसुरेश्वरे प्रत्यंगिरा दक्षकर्ण वामे कामेश्वरे तथा लक्ष्मी प्राणं सदा पातु वदनं पातु केशवः गौरेतो रसनां पातु कंठं पातु महेश्वर स्कंददेशं रतिः पातु भुजौ तो मकरध्वजः शंखनिधिः करौ पातु वक्षः पद्मनिधिस्तथा ब्रह्मे मध्यं सदा पातु नाभिं पातु महेश्वरे कौमारे पृष्ठदेशं तु गुह्यं रक्षतु वैष्णवे वाराही च कटिं पातु चैन्द्रे पातु पदद्वयं भार्यां रक्षतु चामुण्डा लक्ष्मी रक्षतु पुत्रकान् इन्द्रः पूर्वे सदा पातु आग्नेयम् अग्निदेवता यं ये यमः सदा पातु नैऋत्यं नैऋतिस्तथा पश्चिमे वरुणः पातु वायव्यं वायुदेवता सौम्यं सोमः सदा पातु चैशान्यमीश्वरो विभुः ऊर्ध्वं प्रजापतिः पातु यदश्चानन्तदेवता राजद्वारे श्मशाने तु अरण्ये प्रान्तरे तथा जले स्थले चान्तरिक्षे शत्रूणां निग्रहे तथा एताभिः सहिता देवी चतुर्बीजा महेश्वरे प्रत्यंगिरा महाशक्तिः सर्वत्र मां सदावतु इति ते कथितं देवे सारात् सारं परात् परं सर्वार्थ साधनं नाम कवचं परमाद्भुतम् अस्यापि पठनात् सद्य कुबेरोऽपि धनेश्वरः इन्द्राद्याः सकला देवाः धारणात् पठनाद्यतः सर्वसिद्धेश्वरो सन्तः
सर्वैश्वर्यमवाप्नुयुः प्रीतिमन्येऽन्यतः कृत्वा कमलानिश्चलागृहे वाणे च निवसेद्वक्त्रे सत्यं सत्यं न संशयः यो धारयति पुण्यात्मा सर्वार्थसाधनाभिदम् कवचं परमं पुण्यं सोऽपि पुण्यवतां वरा सर्वैश्वर्ययुतो भूत्वा त्रैलोक्य विजयी भवेत् पुरुषो दक्षिणे बाहौ नारे वामभुजे तथा बहुपुत्रवती भूयात् वन्द्यापि लभते सुतम् ब्रह्मास्त्रादीनि शस्त्राणि नैव कृन्तन्ति तत्तनुम् एतत् कवचमज्ञात्वा यो जपेत् परमेश्वरीं दारिद्र्यं परमं प्राप्य सोचिरान् मृत्युमाप्नुयात्। श्रीरुद्रयामलतन्त्रे पञ्चाङ्गखण्डे प्रत्यङ्गिरायाः सर्वार्थसाधनं नामकं कवचं परिपूर्णम्।